ॐ श्री गोदादेवी अष्टोत्तरशतनामावली वं श्रीरङ्गनायक्यै नमः ॐ श्री गोदायै नमः ॐ विष्णुचित्तात्मजायै नमः ॐ सच्चे नमः गोपीवेषदायै नमः वो देव्यै नमः वं भूसुतायै नमः वों भोगशालिन्यै नमः वो तुलसीकाननोद्भूतायै नमः वों श्रियै नमः वों धन्विपुरवासिन्यै नमः ॐ ट्टनादप्रियकर्यै नमः ॐ श्रीकृष्णहितभोगिन्यै नमः ॐ आमुक्तमाल्यदायै नमः ॐ बालायै नमः ॐ रङ्गनाथप्रियायै नमः ॐ वरायै नमः ॐ विश्वम्बरायै नमः कलालापायै नमः ॐ यतिराजसहोदर्यै नमः ॐ कृष्णानुरक्तायै नमः ॐ सुभगायै नमः ॐ सुलभश्रियै नमः ॐ सलक्षणाय नमः ॐ परायै नमः ं लक्ष्मीप्रियसख्यै नमः ॐ श्यामायै नमः ॐ दयाञ्चितदृगञ्चलायै नमः वं फलुञ्ज्याविर्भवायै नमः वों रम्यायै नमः वं धनुर्मासकृतव्रतायै नमः वो चम्पकाशोकपुन्नाग मालतीविलसत्कचायै नमः वो आकारत्रयसम्पन्नाय नमः ॐ नारायणसमाश्रितायै नमः ॐ श्रीमदष्टाक्षरी वों श्रीमदष्टाक्षरीमन्त्रराजस्थितमनोरथायै नमः वों, वों, वों मोक्षप्रधाननिपुणायै नमः ं मन्त्ररत्नादिदेवतायै नमः वो ब्रह्मण्यायै नमः वों लोकजनन्यै नमः वो लीलामानुषरूपिण्यै नमः वों ब्रह्मज्ञायै नमः वो अनुग्रहायै नमः वों मायायै नमः ॐ सच्चिदानन्दविग्रहायै नमः ॐ महापतिव्रतायै नमः ॐ विष्णुगुणकीर्तनलोलुपायै नमः ॐ प्रपन्नातिहरायै नमः ॐ नित्यायै नमः ॐ वेदसौधविहारिण्यै नमः ॐ श्रीरङ्गनाथमाणिक्यमञ्जर्यै नमः ॐ मञ्जुभाषिण्यै नमः ॐ सुगन्धाग्रन्थकर्यै नमः ॐ रङ्गमङ्गलदीपिकायै नमः ॐ ध्वज ॐ वज्राङ्कुशाब्दाङ्कमृदुपादलाञ्चितायै नमः ॐ तारकाकारनकराय नमः ॐ प्रवालमृदुलाङ्गुल्यै नमः ॐ कूर्मोपमेयपादोद्वभागायै नमः ॐ शनपार्णिकाय नमः ॐ वेदार्धभावविदितत्त्वबोधापङ्कजायै नमः ं आनन्दबुद्बुदाकारसुगुल्फायै नमः ॐ परमायै नमः ॐ अनुकायै नमः ॐ सुभाषितायै नमः ॐ मीनकेतनतूणीरचारु जङ्गाविराजितायै नमः ं ककुदज्जानुयुग्माध्यायै नमः ॐ स्वर्णरम्बाबसक्तिकायै नमः ॐ विशालजगनायै नमः ॐ पीनशुश्रोण्यै नमः ॐ मणिमेखिलायै नमः ॐ आनन्दसागरावर्तगम्भीरा भोजनाभिकायै नमः ॐ स्वद्वलित्रिकायै नमः ॐ वं चारुजगत्पूर्णमहोदर्यै नमः ॐ नवमल्लीरोमराज्यै नमः ओं सुधाकुम्भायितस्तन्यै नमः ॐ कल्पमालानिबभुजायै नमः ओं चन्द्रकण्डनकाञ्चितायै नमः ं सुप्रवालाङ्गुलीन्यस्तमहारत्नाङ्गुलीयकायै नमः वों नवारुणप्रवालाबपानिदेशसमञ्चितायै नमः वों कम्बुकञ्च्यै नमः वों सुचुबुकायै नमः वों बिम्बोष्ट्यै नमः वों, वों कुन्ददन्तयुजे नमः ं सुशोभितायै नमः वों मुक्ताशुचिस्मितायै नमः वों चारुचाम्पेयनिभनासिकायै नमः वों दर्पणाकारविपुलकपोलद्वितयां चितायै नमः